नियतं कुरु, नियतं कुरु कर्मत्वं, कर्मत्वं, नियतं कुरु कर्मत्वं। कर्मज्यायो, कर्मज्, you have to join चेर्चालि। कर्मज्यायो ह्यकर्मणः, ह्यकर्मणः न, कर्मज्यायो ह्यकर्मणः। नियतं कुरु कर्मत्वं कर्मज्यायो ह्यकर्मणः। शरीरयात्रा, श like in Shiva, शरीरयात्रा पिचते, पिचते, शरीरयात्रा पिचते। न प्रसिद्ध्ये, न, you have to join चेर्चालि। न प्रसिद्ध्ये, ध्ये महाप्राण, न प्रसिद्ध्ये दकर्मणः, दकर्मणः न प्रसिद्ध्ये दकर्मणः। शरीरयात्रा पिचते न प्रसिद्ध्ये दकर्मणः। नियतं कुरु कर्मत्वं कर्मज्यायो ह्यकर्मणः। शरीरयात्रा पिचते न प्रसिद्ध्येद कर्मणः। You should perform all actions prescribed by the scriptures. It is better to perform actions than to avoid them. If you refrain from actions, even day-to-day living will be difficult. కనుక నువ్వు శాస్త్రప్రోక్తమైన నిత్య కర్మలను చెయ్యి. కర్మను చెయ్యకుండా ఉండే కన్నా కర్మ చెయ్యడమే శ్రేష్టం. కర్మహీనుడవైతే నీకు దైనందిన జీవితం కూడా గడవదు. నియతం కురు కర్మత్వం, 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 నియతం కురు కర్మత్వం। కర్మజ్యాయో హ్యకర్మణః, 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 కర్మజ్యాయో హ్యకర్మణః। నియతం కురు కర్మత్వం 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 కర్మజ్యాయో హ్యకర్మణః। శరీరయాత్రా పిచతే, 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 శరీరయాత్రా పిచతే। న ప్రసిద్ధ్యేద కర్మణః, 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 న ప్రసిద్ధ్యేద కర్మణః। कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद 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 कर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः।